जय श्री राम जय हनुमान संकट मोचन कृपाल, जय श्री राम जय हनुमान संकट मोचन कृपाल। ओम श्री दुर्गा देवी नमः, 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 ओम श्री दुर्गा देवी। सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरण्ये त्र्यंबिके गौरी नारायण ओम जयंती मंगला काली भद्रकाली पाल दुर्गा क्षमा शुभा धात्री स्वाहा स्वाधा नमस्ते। कुंदे दुसारधबलाया सुवसिताया विना भरदण्डिग्राया श्वेतपद्मासना या ब्रह्मचु शंकरी सा मां पातु सरस्वती भगवती निशित। एक कुंदे दुसारधबलाया सुवसिताया विना भरदण्डिग्राया श्वेतपद्मासना या ब्रह्मचु शंकरी सा मां पातु सरस्वती भगवती निश्चितं। श्री दुर्गाय नमः, श्री दुर्गाय, श्री दुर्गाय नमः, श्री दुर्गाय नमः, श्री दुर्गाय नमः, श्री दुर्गाय नमः। जय हिंद, जय भारत। आप सबका स्वागत है। मैं राम नरेश आपसे निवेदन करता हूँ, चैनल को सब्सक्राइब करें, लाइक करें, शेयर करें। सत्य के साथ, सनातन के साथ, धर्म के साथ, विचार के साथ, बुद्धि के साथ, विश्वास के साथ, परंपरा के साथ, विरासत के साथ, अपनों के साथ, राष्ट्र के साथ, दुनिया के साथ, समुद्र के साथ, जल के साथ, वायु के साथ, अग्नि के साथ, आसमान के साथ, सूर्य के साथ, चंद्रमा के साथ, पर्यावरण के साथ, मानवता के साथ, दानवता को जो नष्ट करे उसके साथ, ज्ञान के साथ, विज्ञान के साथ, परंपरा के साथ, विरासत के साथ, शुभ के साथ, लाभ के साथ, प्रत्यक्ष के साथ और प्रत्यक्ष के साथ, ज्ञान के साथ, विज्ञान के साथ हम लोग खड़े थे, खड़े हैं और खड़े रहेंगे। हम रहें या ना रहें, ये राष्ट्र रहनी चाहिए, हम रहें या ना रहें, सत्य रहनी चाहिए, हम रहें या ना रहें, सनातन रहनी चाहिए, हम रहें या ना रहें, धर्म रहनी चाहिए। धर्म एक था, एक है और एक ही रहेगा संसार में। जो भी संसार में सत्य है वही सनातन है, जो सनातन है वही धर्म का है। शुरू करते हैं दुर्गा सप्तशती पाठ का संस्कृत में। ओम श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तश्लोकी प्रथमोऽध्याय। मेधा ऋषि का राजा सुरथ और समाधि को भगवती की महिमा बताते हुए मधु और कैटभ वध का प्रसंग सुनाना। विनियोग। ओम प्रथम चरित्र। ब्रह्मा ऋषि महाकाली देवता गायत्री छंद नंदा शक्ति रक्ततंत्रिका बीजम अग्नितत्त्वं ऋग्वेदं स्वरूपं महाकाली प्रीत्यर्थे प्रथम चरित्र। जपे विनियोग ध्यानं। ओम खड्ग चक्र गदेषु चाप परिधाशूलं मुशुण्डी शिरः शङ्खं सन्दधती कैरेस्त्रिनयनां सर्वाङ्ग भूषाप्रतां नीलास्यं द्योतिमास्य पाददशकां देवी महाकालिकां यामस्त्योऽसत्पितेः परो कमलजो मधुकैटभम्। ॐ नमः चण्डिकायै। ॐ ऐं मार्कण्डेवाचि शर्वाणि श्रूयन्त्या यो मनुकथ्यष्टं निशाम्यं तदुत्वे निस्तारादगत्यतो मम महामाया यानुभावेन यथा मन्वन्तराधिपः सबभुं महाभागः शर्वाणि स्तन्यो रवेः स्वारोचितन्तरे पूर्वे चैत्रवंशसमुद्रः सुरथो नाम राजा भूतिसंस्थे क्षितिरमण्डले तस्य पाल्यतः सम्यकः प्रजापुत्रा निवोरसान् बभूवुः शत्रवो भूपाः कोलाहलबिन्ध्वस्य विनस्तता तस्य तैरभवद् युद्धमति प्रबलदण्डिनः न्यूढेरपि च तेरे युद्धे कोलाहलबिन्ध्वस्विभिः जितः ततः स्वपुरमायातो निजदेशाधिपो अभवतः आक्रान्तः च महाभाग अस्ते अस्तदा प्रभारिभः अमात्यैर्बली बलेभिर्दुष्ट्यो दुर्बलस्य दुरात्मभिः कोशो बलं चापदे तत्रापि स्वपुरे ततः ततो मृगयाभ्याजेन हस्त्याभ्यां सह भूपतिः एकाकी है मारु जगाम गहनं वनं स तत्राश्रममध्राविते द्विजर्वस्य मेधसः प्रशान्ता स्ववनवासिभिः। वा पादाकारि किरणे मुनिस्योपशोभितं तस्थो कञ्चितस्य कालं च मुनीनां तेन सत्यकृतः हतस्येच्छ विरञ्चे यस्मि मुनि वारश्रमे सोचिन्तयत्रथा तत्र मम त्वा कृष्टचेतनमपूर्वेः पालितः पूर्वमया हीनं पुरम् एततः मदभृत्यस्तेर्सद्मृतेर्धर्मस्य पालित नो वा न जाने सः प्रधानो मे सोऽर्हस्ति सदा मदः मम वैरिवशं जातः कानभोगानुपल्यस्यते ये समानुगताः नित्यः प्रसाद धनभोजने अनुवृत्ति ध्रुवं ते अत्यकुर्वन्त्यन्य महीभूताम् असंव्यव्यज्ञयशीलेस्ते कौरवर्धे सततः व्यं सञ्चितः सोऽतिदुःखेन क्षयं कोशो गमिष्यति एतजान्युच्ये सततं चिन्तयामांस पार्थिव तत्र विप्राश्रमा भयासे वेग्यमेकं दर्दसि सः सपृष्ठस्थेन कस्त्वं भो हतुष्यागमने अत्र कः सशोकः एव कस्मात् त्वं दुर्मणा एव लक्ष्यसे इत्याकार्ण्य तस्य भूपते प्रणयोदितं प्रत्युवाच स तं वैश्ये प्रश्नया मनसो नृपः। वैश्य उवाच यमार्थिनां वैश्योर्हमुत्पणो धनिनां कुले पुत्रदारेर्यस्य धनलोभादशा तुभिः विहीनस्य धनेर्दारे पुत्रेराद्याय मे धनं वनं भ्यागतो दुःखिः निस्तास्य बन्धुभिः सोऽहं नो वेदिन्यपुत्राणां कुशलाकुशलान्तिमिकां प्रवृत्ति स्वजनां च ददारं चापसंयुक्ते किं नु तेषां गृहे क्षेमं किं साम्प्रतं कथं ते किं नु सद्भृता दूरमृतां किं नु मे सुता। राजोवाच येर्निरस्तो भवालुब्धो पुत्रधाराधिभिः तेषु किं भवतः स्नेहमनु बन्धनाति मानुषं वैश्यवाच एवमेतीत्यथा प्राह भवान् अस्मद् गतः वचः किं करोमि न बन्धनाति मम निष्ठुरतां मनः येह सत्यं ये पितुर्श्रेयं धनलोब्धेर्निराकृतः प्रतिस्वजनः हार्द च हार्दि तेष्वेव मे मनः किमेतन्याभिजानामि जानापि महामते यत्र प्रेम प्रावरणं चितं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्य च जायते करोमि किं यन् मनस्तेषु प्रीतिर्सु निष्ठुरं मार्कण्डेवासस्तो सहितो विपरीतं मुनिः समुपस्थितो। शैलपुत्र महाश्री महालक्ष्मी चित्र, श्री महासरस्वती चित्र, महिषासुरमर्दिनी चित्र, शैलपुत्री चित्र, ब्रह्मचारिणी चित्र, चंद्रघंटिका चित्र, कुष्मांडा चित्र, अष्कंदमाता चित्र, कात्यायनी चित्र, महाकालरात्रि, महागौरी, सिद्धात्री समाधीर्णां वैश्वे असो स नो पार्थिवी वस्तुतं कृत्वा तुंसो यथा न्यायं यथार्थतेनु संविदम् उपविष्टो कथा आकाशीर्पार्थिवो राजोवाच भगवत्वामहं प्रष्टुमिच्छामीकं वदस्व ततः दुःखाय यन्मे मनसः स्वाचित्यायता विना मम त्वं गतराजस्य राज्या एङ्गिलेष्वपि जानतोऽपि यथाज्ञस्य किमेन मुनिसत्तम् अयं च निवृतः पौत्रैर्धारन्ते स्वजने च सत् सुहार्दि तथा प्यति एवमेष तथाहं च इतो दुष्टदोषे अपि विश्ये मम त्वाकृष्टा मानुषो वागिमेतमाभागा यन्यमोहे ज्ञानी नोरपि ममास्य च भवत्येषां विवेकानन्दस्य मूढता ऋषिवाच ज्ञानमस्ति समस्तस्य जन्तोरविश्य गोचरे विश्वस्य महाभाग याति चैवं पृथक् पृथक् दिवानन्दा प्राणिनां केचिन्द्रात्रावध्वस्तथापरि केचिद्वा तथा रात्रो पाणिनस्तुल्य दृश्यत ज्ञानिनो मनुजाः सत्यं किन्तु मीनो हि केवलं यतो हि ज्ञानिनं सर्वे पशुपक्षी मृगादयः ज्ञानं च तन् मनुष्याणां यत्तेषां मृगपाक्षिणां मनुष्याणां च यत्तेषां तुल्य मन्यत्योऽथोभयो ज्ञानी ज्ञाने अपि सति पश्येतान् पताङ्गश्चावच तुषु कनमोक्षा दृशापोहापि मानानपि क्षुधा मानुषाः मनुजव्याघ्रसा विलासा साभ्यासा सुतान् प्रतिलोभात् प्रयुक्तोपकराय न अवेतानि किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसार स्थितिकारिणा अन्यत्र तन्यत्र विश्वमय कार्यो योग निन्द्रा जगत्पते जगत्पते महामाया हरेश्चेषां तथा सम्मोहयेति जगत्। ज्ञानिनापि चेतांसि देवी भगवती हीशां बलात् कृष्यमोहाय महामनः पचति तथा विसृते विश्वे जगदेचाचरम्। तेषां प्रसन्ना वरदा निशां भवति मुक्ते सा विद्या परमा मुक्ते हेतुर्भूता सनातनी संसारबन्धो हेतुश्च चैव सर्वेश्वरी। राज उवाच भगवान् काहि सा देवी महामायेति यं भवं प्रवृत कथमुत्पन्ना सा कर्मास्य द्विजः यत् प्रभावा स च देवी यत् स्वरूपं युद्धवता तत् सर्व श्रोतुमिच्छामि तत् त्वत्तो ब्रह्मविदावरम्। ऋषिवाच नित्ये सा जगन्मूर्ति सर्वमिदं ततं तथापि तत्त्वमसि चेत् प्रियतां मम देवानां कार्यसिद्ध्यर्थमाविसा यदा उत्पन्नेति सदा लोके सा नित्याय विधीयते योगनिन्द्रा यदा विष्णोर्जगत्रेरकारणे कर्णे आस्त्रियः शेषं भजत्कल्पान्ते भगवान् प्रभु तथा द्वासुरो घोरे विख्यातो मधुकेटभो विष्णुकर्णमलोर्धतो हन्तो ब्राह्मणमतो स नाभिकमले विष्णु स्थितो ब्रह्म प्रजापति दृष्ट्वा तावसुरं योग्रा प्रसुप्त च जनार्दनं दृष्ट्वा योगनिन्द्रा तामेकाश्रित्या स्थिते विबोधनार्थे हरे हरितेऽत्र कृतालयां विश्वेश्वरी जगद्धात्री स्थितिः संसारकारिणीं निन्द्रा भगवती विष्णोरतुलां तेजसां प्रभो। ब्रह्मोवाच त्वं स्वाहा त्वं स्वाधा त्वं वष्टा स्वाकारित्मका सुधा त्वं क्षरे नित्ये त्रिधा मात्रा स्मृता अर्धमात्रा स्थिता नित्या यानुचारे विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी प्रा त्वयेद् विश्वे त्वयेद् सृजते जगत् त्वयेद् पाल्यते देवी त्वम् अस्त्यन्ति च सर्वदा विसृष्टो सृष्टरूपा त्वं स्थिते स्थितिरूपां च पालेन तथा संहितरूपान् जगतो जगन्यमाता महाविद्या महामाया महामेधा महास्मृति महामोहा च भगवती महादेवी महासुरा प्रकृतिसत्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिश्चिं दारुणं यस्ते लज्जाभूषिता दृष्टि शान्ति शान्तिरेव च खण्डगिनी शूलिनी। घोड़ा गर्दनी गर्दिनी गर्दनी चक्रिणी तथा शांकिनी चापनी बाणभुषुण्डी सौम्या शेष सुंदरी परापरायणा परापरायणा परमा त्वमेव परमेश्वरी यच्च किञ्चित्त्वत्ते सद सदाभाखिलात्मिका सर्व तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयते तथा यया यया त्वया जगद्धात्री जगत्सृष्टा जगत्मुक्ति यो जगत् सोऽपि निन्द्राविसन्निधः कस्त्वास्तु महेश्वरः विष्णुशरीरग्रहण ग्रहणं हमीशान एव च कारितास्ते यतो अत अतस्त्वा हिं करोतु शक्तिमान् भवति। कारितसो ते करोति शक्तिमान् भवेत् सा त्वामामिति प्रभावे स्वैरुद्रारे देवीरस्तुता मोहयेतो दुराधारसा वसुरो मधुकेटभो प्रबोधं च जगत् स्वामी नियतां लघु प्रबोधस्य ज्ञातास्मि हन्तु तेव महासुरा ऋषिवाच एव सुता तदा देवी तावता गो वेदसा विष्णोर्प्रबोधनार्थाय नियन्तु मधुकेटभ नेत्रस्य नासिका कावाहो हृदय देहं दास्ता निर्गित दर्शना तथे ब्राह्मणो जन्म औतरस्थं च जगन्नाथा मुक्तो जनार्दन एकारण स दुष्टो च तमधुकेटभो दुरात्मे कार्यमुच्ये ब्राह्मणे जानितो शमुद्यतसं युद्धे युद्धे भगवान् हरि पञ्चवर्षसहस्राणि बाहुप्रहरणेन विभो तावदेशे विमुक्तो महामाया विमोहितुम् उक्तवन्तो वरो अस्मतुं विप्रतामिति केशवं श्रीभगवानुवाच भवेदामद्य मे तुष्टो मा बान्ध्यभुं भावपि किमिन्येन वरेणात्र एतावधे मृतः मम ऋषिवाच अवाञ्छिताभ्यामिति तदा सर्वमापोयमयं जगत् विलोक्येताभ्य गर्दिता भगवान् कमलेक्षण आवाञ्छाय नो यत्रोऽपि सलीलेन परिलुप्तता ऋषिवाच इतेति उक्त्वा भगवता शङ्खचक्रगदाभूता कृत्वा चक्रेण वे चिच्छेने जघ्ने शिरसि तयो एवमेषां समुत्पन्ना ब्राह्मणा गङ्गस्तुता स्वयं प्रभावम्यस्या दिव्यास्तु भूयः शृणु वदामि ते मे ते ऐं ॐ इति श्रीमार्कण्डेय पुराणे सर्वाणिके मन्वन्तरे श्रीदेवी महात्म्य। मधुकैटभवधो नाम प्रथमोऽध्याय वाच 14 अर्धश्लोक 24 श्लोक 36 एवं आदित्य 104। इस प्रकार से हम लोग का प्रथम अध्याय संस्कृत में पूर्ण हुआ। आप सबको सत्संग में जय श्री हरि, जय श्री हरि, जय श्री।